अथ सप्तदशोऽध्यायः अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठातु का कृष्ण स अथ सप्तदशः अध्यायः श्रद्धात्रय विभाग योगः अर्जुनः उवाच ए शास्त्रविधिं उत्सृज्य यजन्ते श्रद्धया अन्विताः तेषां निष्ठा तु का कृष्णा

शास्त्रविधिमुत्सृज्य <Sessiz Galatasaray> येषास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः यजन्ते श्रद्धयान्विताः तेषाम् निष्ठातु का कृष्णा तेषाम् निष्ठा तु का कृष्णा सत्त्वमाहोरजस्तमः सत्त्वमाहोरज शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः येषास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विता तेषाम् निष्ठातुका कृष्णसत्त्वमाहोरजस्तमः तेषाम् निष्ठातुका कृष्णसत्त्वमाहोरज ्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषाम् निष्ठातुका कृष्णसत्त्वमाहोरजस्तमः येषास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषाम् निष्ठातुका रजस्तमः